श्री गणेशाय नमः। श्री गणेशस्तुतिः। विष्णुर्वाच्य ईषत्वं स्तोतुमिच्छामि ब्रह्मज्योतिःसनातनं निरूपितुमशक्तोऽहम् अनुरूपं निहकं प्रवरं सर्वदेवानां सिद्धानां योगिनां गुरुं सर्वस्वरूपं सर्वेशं ज्ञानराशिस्वरूपिणम् अव्यक्तमक्षरं नित्यं सत्यमात्मस्वरूपिणं वायुतुल्यातिनिर्लिप्तं चाक्षतं सर्वसाक्षिणं संसारार्णवपारे च मायापूते सुदुर्लभे कर्णधारस्वरूपं च भक्तानुग्रहकारकम् वरं वरेण्यं वरदं वरदानामपीश्वरं सिद्धं सिद्धिस्वरूपं च सिद्धिदं सिद्धिसाधनं ध्यानातिरिक्तं ध्येयं च ध्यानासाध्यं च धार्मिकं धर्मस्वरूपं धर्मज्ञं धर्माधर्मफलप्रदं बीजं संसारवृक्षाणां अङ्कुरं च तदाश्रयं स्त्रीपुण्यपुंसकानां च रूपमेतदतीन्द्रियं सर्वाद्यमग्रपूज्यं च सर्वपूज्यं गुणार्णवं स्वेच्छया सगुणं ब्रह्म निर्गुणं चापि स्वेच्छया स्वयं प्रकृतिरूपं च प्राकृतं प्रकृतेः परं त्वं स्तोतुमक्षमोऽनन्तः सहस्रवदनेन च न क्षमः पञ्चवक्त्रश्च न क्षमश्चतुराननः सरस्वती न सक्ता च न शक्तोऽहं तव स्तुतौ न शक्ताश्च चतुर्वेदाः के वा ते वेदवादिनः इदं विष्णुकृतं स्तोत्रं गणेशस्य च यः पठेत् सायं प्रातश्च मध्याह्ने भक्तियुक्तः समाहितः तद्विघ्ननिघ्नं कुरुते विघ्नेशः सततं मुने वर्धते सर्वकल्याणं कल्याणजनकः सदा स्थिरा भवेद् गृहे लक्ष्मीः पुत्रपौत्रविवर्धिनी सर्वैश्वर्यमिह प्राप्य ह्यन्ते विष्णुपदं लभेत् फलं चापि च तीर्थानां यज्ञानां यद् भवेद् ध्रुवं महतां सर्वदानानां श्रीगणेशप्रसादः। ॐ श्री ब्रह्म वैवर्त पुराणे श्री गणपति खंडे श्री विष्णु कृता श्री गणेश स्तुति संपूर्णम्। ओम श्री गणेशाय नमः। अगर आपको वीडियो पसंद आया हो तो हमारे चैनल को लाइक और सब्सक्राइब जरूर करें। धन्यवाद।